ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత 13వ అధ్యాయం క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగం 25వ శ్లోకము. ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మనా అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. కొందరు ధ్యానము ద్వారా, కొందరు జ్ఞాన సముపార్జన ద్వారా, మరికొందరు కర్మ మార్గము ద్వారా పరమాత్మను దర్శించటానికి ప్రయత్నిస్తారు. ధ్యానేనాత్మని ध्यानेनात्मनि పశ్యంతి पश्यन्ति ధ్యానేనాత్మని పశ్యంతి ध्यानेनात्मनि पश्यन्ति కేచిదాత్మానమాత్మనా केचिदात्मानमात्मना కేచిదాత్మానమాత్మనా केचिदात्मानमात्मना ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మనా ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना అన్యే अन्ये సాంఖ్యేన साङ्ख्येन యోగేన योगेन అన్యే సాంఖ్యేన యోగేన अन्ये साङ्ख्येन योगेन కర్మయోగేన कर्मयोगेन చాపరే चापरे కర్మయోగేన చాపరే कर्मयोगेन चापरे అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे। ధ్యానేనాత్మని ध्यानेनात्मनि పశ్యంతి पश्यन्ति ధ్యానేనాత్మని పశ్యంతి ध्यानेनात्मनि पश्यन्ति కేచిదాత్మానమాత్మనా केचिदात्मानमात्मना కేచిదాత్మానమాత్మనా केचिदात्मानमात्मना ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మనా ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना అన్యే अन्ये సాంఖ్యేన साङ्ख्येन యోగేన योगेन అన్యే సాంఖ్యేన యోగేన अन्ये साङ्ख्येन योगेन కర్మయోగేన कर्मयोगेन చాపరే चापरे కర్మయోగేన చాపరే कर्मयोगेन चापरे అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे। ధ్యానేనాత్మని పశ్యంతి ध्यानेनात्मनि पश्यन्ति కేచిదాత్మానమాత్మనా केचिदात्मानमात्मना అన్యే సాంఖ్యేన యోగేన अन्ये साङ्ख्येन योगेन కర్మయోగేన చాపరే कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। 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 ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति। केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन। कर्मयोगेन चापरे। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना। अन्ये साङ्ख्येन योगेन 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 कर्मयोगेन चापरे। सर्वं श्रीकृष्णार्पणमस्तु।